नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो उवच्छायाणम् नमो लोय सव्वसाहूणम् तीसो पञ्चनमुकारो सव्वपावपणासनो मङ्गलाणं च सवेसि पढमं हवै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम्
सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो उवच्छायाणम् नमो लूयि सव्वसाहूणम् ईसो पञ्चनमुकारो सव्वपावपणासणो मङ्गलाणं च सवेसि पढमं हवै मङ्गलम् नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो उवच्छायाणम् नमो लूयि सव्वसाहूणम् ईसो पञ्चनमुकारो सव्वपावपणासणो मङ्गलाणं च सवेसि पढमं हवै नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो उवच्छायाणम् नमो लूयि सव्वसाहूणम्